నమస్తే అండి కే సత్యవతి భక్తి పాటలకి స్వాగతం శివుని అష్టోత్తర శతనామావళి ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः ॐ खड्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिविष्णाय नमः विष्टा म्बिकानादाय नमः ॐ श्रीकण्ठाय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ सितिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ഓം ഭീമാ ഓം പരശുഹസ്ത നമ ഓം മൃഗപാണയ നമ ഓം ജട്ടാധാരായ നമ ഓം കൈലാസവാസനെ നമ ഓം കവചിനം കട്ടോരാം ത്രിപുരാം വൃഷാകോം വൃഷാഭാരൂഢായ ഓം ഭസ്മോ ദൂളിതവിഗ്രഹായ നമ ഓം സാമപ്രിയാ ഓം സർവമായാ ഓം ത്രയൂ മൂർ तये नमः ओम् अनीश्वर अनीश्वराय नमः ॐ सर्वज्ञायाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चभक्ताय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ ॐ हिरण्यरेतसे नमः ॐ दुर्दर्शाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरी धन्वने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवास वाससे नमः ॐ पुराराता पुरारातारातये नमः ॐ भगवते नमः ॐ ॐ प्रमादादिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतन तनवे नमः ॐ जगत्त्वापिने नमः ॐ जगद्गुरवे नमः ॐ ॐ व्योमकेशाय नमः ॐ ॐ महासेवजनकाय नमः ॐ चारुविक्रमाय नमः ෆෝම් රුද්‍රායෙන් මහා, ෆෝම් භෝතපතයේන මහා, ॐ स्थाणवे नमः ॐ महिर्बुध्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ कण्डपरासवे नमः ॐ अजाय अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः महा, ॐ अव्ययाय नमः ॐ अरहे नमः ॐ पूषदन्तविधे नमः अव्यग्राय नमः दक्षद्वरहराय नमः ॐ हर्ता हर्ताय हराय नमः ॐ भगनेतृविदे नमः अव्य ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपादे नमः ॐ अपवर्गप्रदाय नमः ॐ ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः श्रीकेदारेश्वरस्वामिने नमः నానావిధ పరిమళపుష్పా సమర్పయామి